युवकः युवकः कृपया लिखतु। युवकः लिखति युवकः लिखति युवकाः कृपया लिखतु। युवकाः लिखन्ति युवती कृपया पठतु। युवती पठति युवत्यः कृपया पठतु। युवत्यः पठन्ति छात्रः क्रीडति छात्राः क्रीडन्ति माता पचति मातरः पचन्ति। किम् एतत् स्पष्टमस्ति वा न? क्रीडति क्रीडन्ति पचति पचन्ति खादति खादन्ति। एकवचनं बहुवचनं। कृपया अहम् एकवचनं वदामि, भवन्तः सर्वे बहुवचनं वदतु। पठति पठन्ति कृपया उच्चैः वदतु। पठति पठन्ति गायति गायन्ति स्मरति स्मरन्ति पश्यति पश्यन्ति वदति वदन्ति पिबति पिबन्ति खादति खादन्ति। किम् एतत् स्पष्टमस्ति वा न? कृपया सर्वे एकमेकं वाक्यं वदतु। बालकाः क्रीडन्ति बहु समीचीनं। कृपया शिक्षकाः पाठयन्ति बहु समीचीनं। भवान्? हितेशः तुदति हितेशाः तुदन्ति तुदन्ति तुदति वा तुदति? हितेशः तुदति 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 अर्थात माना दुख देना। हितेशाः तुदन्ति युवकाः गच्छति युवकाः गच्छन्ति। स्पष्टमस्ति वा न? युवकः लिखति अहं लिखामि। युवकः लिखति अहं लिखामि। अहं लिखामि वयं लिखामः। वयं लिखामः। अहं पठामि वयं सर्वे पठामः। अहं भाषणं करोमि वयं भाषणं कुर्मः। किम् एतत् स्पष्टमस्ति वा न? अहं वयम्। अहं मोदकं खादामि वयं मोदकं खादामः। अहं जलं पिबामि वयं जलं पिबामः। स्पष्टम्? पठामि कृपया वदतु। बहुवचनं पठामि पठामः। गायामि गायामः स्मरामि स्मरामः पश्यामि पश्यामः वदामि वदामः पिबामि पिबामः खादामि खादामः। एतत् स्पष्टमस्ति? केचन क्रियापदाः विशिष्टानि सन्ति। तर्हि जानाति जानन्ति जानाति जानन्ति करोति
कुर्वन्ति शृणोति शृण्वन्ति ददाति ददति माता भोजनं ददाति माता भोजनं ददाति मातरः भोजनं ददति युवकः पुस्तकं गृह्णाति युवकाः पुस्तकं गृह्णन्ति शिशुः रोदिति शिशवः रुदन्ति शिशुः रोदिति शिशवः रुदन्ति केचन विशिष्टाः केचन क्रियापदाः विशिष्टाः वयं सर्वे मिलित्वा पश्यामः केचन विशिष्टाः करोति करोति कुर्वन्ति जानाति जानन्ति ददाति ददति स्वीकरोति स्वीकुर्वन्ति स्वीकरोति स्वीकुर्वन्ति शक्नोति शक्नुवन्ति शक्नुवन्ति रोदिति रुदन्ति रुदन्ति रोदिति रुदन्ति चिनोति चिन्वन्ति एतत् स्पष्टमस्ति वा न कृपया विशिष्टक्रियापदस्य उपयोगं कृत्वा एकमेकं वाक्यं वदतु मालाकारः पुष्पं चिनोति चिनोति मालाकारः पुष्पाणि चिन्वन्ति पुष्पाणि चिन्वन्ति बहु समीचीनं कृपया अहं श्लोकं शृणोमि वयं श्लोकं अन्यपुरुषार्थे कृपया भवान् एकं भारतीयाः संस्कृतस्य प्रचारं कर्तुं शक्नुवन्ति शक्नुवन्ति एकवचनं भारतीयः संस्कृतप्रचारः कर्तुं शक्नोति शक्नोति शक्नुवन्ति माता धनं ददाति ददाति मातरः धनं ददति ददति रचकः वस्त्रं प्रक्षालति रचकाः वस्त्रं प्रक्षालयन्ति एतत्तु विशिष्टानि नास्ति न आचार्य महोदय प्रक्षालयति विशिष्टं नास्ति विशिष्टं नास्ति एतत् भवान् यत् दर्शयति तस्य उपयोगं कृत्वा ते रचयन्ति जानाति करोति ददाति स्वीकरोति स्वीकरोति करोतु स्वीकुर्वन्ति समीचीनं स्पष्टं तर्हि अपरं तु उत्तमपुरुषे अपि विशिष्टानि क्रियाणि सन्ति करोमि अहम् अहम् अहं मालां अहं मालां रचयामि करोमि रचनां करोमि अहं मालां रचयामि रचनां मालां रचयामि करोमि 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 अहं मालायाः रचनां करोमि अहं लेखस्य रचनां करोमि वयं लेखस्य रचनां कुर्मः आज तू आज भणावाने हेतु खबर है अहं मन्दिरं गच्छामि वयं मन्दिरं गच्छामः अहं संस्कृतं जानामि वयं सर्वे संस्कृतं जानीमः अहं गीतं शृणोमि वयं गीतं शृण्मः अहं पुस्तकं स्वीकरोमि वयं पुस्तकं स्वीकुर्मः अहम् आङ्ग्लभाषायां वक्तुं शक्नोमि वयम् आङ्ग्लभाषायां वक्तुं शक्नुमः शक्नुमः कृपया अहम् एकवचनं वदामि भवन्तः सर्वे बहुवचनं वदतु करोमि भगवत् महोदय कृपया कुर्मः करोमि कुर्मः जानामि जानीमः जानीमः दद्मः ददामि दद्मः स्वीकरोमि स्वीकुर्मः शक्नोमि रोदिमि रुदिमः
चिनोमि चिनुमः चिनोमि चिनुमः कृपया एतस्य वाक्य शब्दस्य प्रयोगं कृत्वा वाक्यं रचयतु अहं किञ्चित् संस्कृतभाषा जानामि भाषां जानामि वयं संस्कृतभाषां जानीमः समीचीनं बहु समीचीनं यथा बालकः लिखति तथा अहं न किंचित फॉन्ट अल्प थोड़ा साइज अहं वयं अहं न रोदिति यथा तथा नास्ति अहं वयं कृपया यथा बालकः रोदिति तथा अहं न रोदिति यथा बालकाः रुदन्ति तथा वयं न रुदिमः न रुदिमः बहु समीचीनं शोभनं क्षम्यतां भवति अहं काव्यरचनां जानामि वयं काव्यरचनां जानीमः किंचित अधः क्रियते चेत् इतोपि स्पष्टता जायते આટલા જ છે 16 યસ ના હજી મોક્ષદાર નહીં દેખાય बालकः पुस्तकं अहं पुस्तकं स्वीकरोमि वयं पुस्तकं स्वीकुर्मः अहं पुस्तकं स्वीकरोमि वयं पुस्तकं स्वीकुर्मः एतत् स्पष्टमस्ति अहं वयं बालकः बालकाः केचन क्रियापदानि सन्ति कोऽपि समस्या कापि समस्या भगीरथः विद्यालयं गच्छति पाठं पठति भगीरथः विद्यालयं गत्वा पाठं पठति ऋषिः वनं गच्छति तपं करोति ऋषिः वनं गत्वा तपं करोति समीचीनम् अहं मंदिरं गत्वा देवं नमामि अहं कार्यालयं गत्वा कार्यं करोमि गच्छामि गत्वा पठति पठित्वा वयं अल्टर F1 अहम् एकवचनं वदामि भवन्तः बहुवचनं वदतु पठति अहं वर्तमानकालं वदामि भवन्तः त्वा प्रत्यये वदतु कृपया पठति पठित्वा पठति पठित्वा चलति चलित्वा धावति धावित्वा खनति खनित्वा स्मरति स्मृत्वा कृपया एतस्य वाक्यस्य शब्दस्य प्रयोगं कृत्वा एकमेकं वाक्यं वदतु कृपया अहं स्मृत्वा वाक्यं वदामि बहु समीचीनं खनति अर्थात् खनन करणं मरीचिकां खनित्वा नास्ति कृषकः खनित्वा सस्यं रोपयति एतत् श्रमिकाः भूमिं खनित्वा बीजं रोपयन्ति कृपया अहं श्लोकानि स्मृत्वा अभ्यासं करोमि भवान् किञ्चित् उपरि भवान् समीपे बहूनि क्रियापदानि सन्ति कृपया भवान् यत्किमपि स्वीकर्तुं शक्यते हस्तं प्रक्षालयित्वा भोजनं क्रियताम् एतत् स्पष्टं हस्तं प्रक्षालयित्वा भोजनं क्रियताम् प्रक्षालयित्वा कथं भविष्यति प्रक्षाल्य उपसर्गसहितं क्रियापदमस्ति क्षालयित्वा
प्रक्षालयित्वा भोजनं क्रियताम्। एतत्तु त्वा प्रत्यये अपि कापि प्रायः भवति इति भवति। विशिष्टानि क्रियापदानि सन्ति। ददाति दत्त्वा दत्त्वा, पचति पक्त्वा नृत्यति नर्तित्वा वदति उदित्वा, भक्ति उक्त्वा, नमति नत्वा, दहति दग्ध्वा, गायति गीत्वा। गायकः गायति मञ्चे उपविशति, गायकः गीत्वा मञ्चे उपविशति, गायकः गीत्वा मञ्चे उपविशति। भक्तः देवं नमति मन्दिरं गच्छति, भक्तः देवं नत्वा मन्दिरं गच्छति। स्पष्टं? कृपया एतस्य शब्दस्य प्रयोगं कृत्वा एकमेकं वाक्यं वदतु। माता भोजनं पक्त्वा पाकशालां गच्छति। बहु समीचीनं। वदतु, पुनः वदतु। माता भोजनं पक्त्वा पाकशालां गच्छति। माता भोजनं पक्तुं पाकशालां पक्तुं क्षम्यतां पक्तुं इति तु अनन्तरम्। अत्र अद्य कृपया भवती नर्तकी मञ्चे नर्तित्वा गृहं गच्छति। नर्तित्वा गृहं गच्छति। समीचीनं। रूपः भिक्षुकेन दानं दत्त्वा भिक्षुकाय दानं दत्त्वा समीचीनं। प्रासादं गच्छति। बहु समीचीनं। भवान्? आचार्यः उदित्वा भोजनं करोति। उदित्वा भोजनं करोति। माता भोजनं पक्त्वा सन्तोषम् अनुभवति। अहं वाक्यं ददामि। माता भोजनं पचति, शयनं करोति। माता भोजनं पक्त्वा शयनं करोति। स्पष्टं? माता भोजनं पक्त्वा सन्तोषम् अनुभवति। इति तु सत्यम्। इति तु सत्यं सत्यम्। सत्यं न शुद्धम्। अन्य कोऽपि इच्छति? एतत्तु बालकः पठिष्यति, पुस्तकं स्वीकरोति। बालकः पठितुं पुस्तकं स्वीकरोति। युवकः लेखिष्यति, लेखनीं क्रीणामि। क्रीणाति। युवकः लेखितुम् इच्छति, युवकः लेखितुं लेखनीं क्रीणाति। रामस्य सेना लङ्कां गच्छति, सेतुं निर्माति। रामस्य सेना लङ्कां गन्तुं सेतुं अयम् अंशः निर्माति। वयं अंशतो तुमुन् तर्हि गच्छति गन्तुं पठति पठितुं पतति कृपया वदतु भगिनी महोदय। पतितुं पतति पतितुं सर्वे मिलित्वा वदतु कृपया। खादति खादितुं पुनः एकवारं गच्छति गन्तुं पठति पठितुं पतति पतितुं खादति खादितुं कृपया एकमेकं वाक्यं वदतु।
पठितुं विद्यालयं गच्छन्ति बहु समीचीनं वयं संस्कृतं पठितुम् अत्र मिलामः समीचीनम् आचार्यः संस्कृतस्य प्रचारः कर्तुम् इच्छति कर्तुम् इच्छति एतत् समीचीनम् तुमुल प्रत्ययादि केचन विशिष्टानि तर्हि नमति कृपया सर्वे अहं वदामि भवन्तः सर्वे वदन्तु नमति भगिनी महोदय नमति नन्तुं पचति पक्तुं चिनोति गायति गातुं छीनाति छेत्तुं अर्थात टुकड़ श्रमिकः वृक्षं छेतुं छेतुं नास्ति छेत्तुम् अस्ति वृक्षं छेतुं वनं गच्छति कृपया एतस्य शब्दस्य प्रयोगं कृत्वा एकमेकं वाक्यं भक्तः नन्तुं मन्दिरं गच्छति भक्तः नन्तुं मन्दिरं गच्छति समीचीनम् अहं गातुं नेच्छामि गातुं नेच्छामि भवति इच्छन्ति तर्हि अनन्तरं अहम् आम्रवृक्षः न छेत्तुम् इच्छामि न छेत्तुम् इच्छामि बहु समीचीनं किमर्थम् आम्रवृक्षमेव वृक्षमेव नेच्छति आम्रवृक्षः बालकः पुष्पं छेत्तुम् उद्यानं गच्छति अहं सन्धिखाद्य पक्तुम् इच्छामि सन्धिखाद्य पक्तुम् इच्छामि समीचीनं कोऽपि समस्या नास्ति। कापि समस्या तर्हि धन्यवादः तुमन् प्रयोगः भवति वा ल्यप् प्रत्ययः अहं तु न जानामि तस्य विषये गते कालांशे तु अहं विलम्बेन आगतवान् अतः मया न ज्ञातवान् तुमन् प्रत्ययः भवति वा अथवा तु ल्यबन्तः भवति इति तत्र इदानीं पाठनवेलायां विशिष्टक्रियापदानि सन्ति एवं त्वाप्रत्ययः अनन्तरं तुमन् अस्ति वा ल्यबन्तं तदहं न जाने अतः तुमन्तस्य स्थाने अहं ल्यबन्तस्य प्रयोगः कदाचित् पाठे तु चिन्ता नास्ति किन्तु विशिष्टानि क्रियापदानि वर्तमानकाले आं विशिष्टानि एव सन्ति सम्बन्धत्वात् प्रयोगाः विशिष्टानि त्वान्त क्रियापदानि सर्वं तुमुलन्त क्रियापदानि तस्य तावत् वस्तुतः दुर्बलितम् अस्ति। वदतत्कृतं तर्हि तद् रेवन्तं पाठयतु तदपि विशिष्टमस्ति सर्वं चिंता नास्ति अस्तु वदतु सोनम जी कैसा लगा क्या ठीक था सब कुछ